श्री आदिवाराही स्तोत्रम्। नमोस्तु देवी वाराही जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवती प्रिये। जय क्रोडास्तु वाराही देवी त्वं च नमाम्यहम्। जय वाराही विश्वेशी मुख्यवाराही ते नमः। मुख्यवाराही वन्दे त्वाम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमः स्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः। बाह्वो स्तम्भकरी वन्दे त्वां जिह्वा स्तम्भकारिणी। स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं। शीघ्रं वश्यं च कुरुते योग्नौ वाचात्मिके नमः। चतुष्टयरूपे त्वां शरणं सर्वदा भजे। होमात्मके फड्रूपेण जय आद्यानने शिवे। देहि मे सकलान् कामान् वाराही जगदीश्वरी। नमस्तुभ्यं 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 नमो नमः। इदमाद्यानना स्तोत्रं सर्वपापविनाशनं। पठेद्यः सर्वदा भक्त्या पातकैर्मुच्यते तथा। लभन्ते शत्रवो नाशं दुःखरोगापमृत्युवः। महदायुष्यमाप्नोति अलक्ष्मीर्नाशमाप्नुयात्। इति श्री आदिवाराही स्तोत्रं संपूर्णम्। సంస్కృత స్తోత్రాలు, శ్లోకాలు, సూక్తాలు సింప్లిఫై చేసి అందరికీ సులభంగా అందించడమే సింపుల్ స్తోత్రాధ్యాయం. దానివల్ల మన సంస్కృతి అందరికీ చేరువవుతుంది అనేది మా ఆలోచన. మా ఆలోచన మీకు నచ్చినట్లయితే మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి. అలాగే మీరు ఏదైనా స్తోత్రం నేర్చుకోవాలి అనుకుంటే కామెంట్ రూపంలో మాకు తెలియచేయండి. సింపుల్ స్తోత్రం వీలైనంత సింపుల్ ఫార్మెట్ లో మీకు కావలసిన ఆ స్తోత్రాన్ని అప్లోడ్ చేస్తుంది. మన ఈ సింపుల్ ఛానల్ గ్రోత్ కోసం మీరు చేయవలసిన సింపుల్ పని సబ్స్క్రైబ్ చేయడం, అలాగే నేర్చుకోవాలి అనుకునే వారికి సింపుల్ గా షేర్ చేయడం. మీకు ఏ స్తోత్రం కావాలో వెంటనే కామెంట్ చేయండి. తప్పకుండా సబ్స్క్రైబ్ చేయండి. శ్రీ కిరాతవారాహి స్తోత్రం. ఉగ్రరూపాం మహాదేవీం శత్రునాశన తత్పరాం క్రూరాం కిరాతవారాహిం వందేహం కార్యసిద్ధయే. స్వాపహీనాం మదాలస్యాం అప్రమత్తామతామసీం దంష్ట్రాకరాలవదనాం వికృతాస్యాం మహారవాం. ఊర్ధ్వకేశీం ఉగ్రధరాం సోమసూర్యాగ్నిలోచనాం లోచనాగ్నిస్ఫులింగాధ్యైర్ భస్మీకృత్వా జగత్రయం. జగత్రయం మోదయంతీం అట్టహాసైర్ముహుర్ముహుః ఖడ్గం చ ముసలం చైవ పాసం శోణితపాత్రకం. దదతీం పంచశాఖైస్వై స్వర్ణాభరణభూషితాం గుంజామాలాం శంఖమాలాం నానారత్నవిభూషితాం. వైరిపత్నీ కంఠసూత్రచ్ఛేదనక్షురరూపిణీం క్రోధోద్ధతాం ప్రజాహంతృక్షురికేవ స్థితాం సదా. జితరంభోరుయుగళాం రిపుసంహారతాండవీం రుద్రశక్తిం పరాం వ్యక్తాం ఈశ్వరీం పరదేవతాం. విభజ్య కంఠదంష్ట్రాభ్యాం పిబంతీమసృజం రిపుః గోకంఠమివ శార్దూలో గజకంఠం యథా హరిః. కపోతాయాశ్చ వారాహి పతత్యసనయా రిపౌ సర్వశత్రుం చ శుష్యంతి కంపంతి సర్వవ్యాధయః. విధు విష్ణు శివేంద్రాద్యా మృత్యుభీతిపరాయణాః ఏవం జగత్రయక్షోభకారక క్రోధ సంయుతాం. సాధకానాం పురస్థిత్వా ప్రవదంతిం ముహుర్ముహుః ప్రచరంతిం భక్షయామి తపస్సాధకతే రిపూన్. తేపి యానో బ్రహ్మజిహ్వా శత్రుమారణ తత్పరాం స్వగసృన్మాంసమేధోస్తి మజ్జా శుక్లాని సర్వదా. భక్షయంతిం భక్తశత్రో రచిరాత్ ప్రాణహారిణీం ఏవం విధాం మహాదేవీం యాచేహం శత్రుపీడనం. శత్రునాశనరూపాణి కర్మాణి కురు పంచమి సర్వశత్రువినాశార్థం త్వామహం శరణం గతః. తస్మాదవశ్యం శత్రూణాం వారాహి కురు నాశనం
पातुमिच्छामि वाराहि देवी त्वं रिपुकर्मतः। मारयसु महादेवी तत्कथां तेन कर्मणा। आपदः शत्रुभूताय ग्रहोद्धाराजकाश्च याः। नानाविधाश्च वाराहि स्तम्भयासु निरन्तरं। शत्रुग्रामगृहान् देशान् राष्ट्राण्यपि च सर्वदा। उच्चाटयासु वाराहि वृकवत्प्रमदासु तान्। अमुकामुकसंज्ञाश्च शत्रूणां च परस्परम्। विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं। यथा नश्यन्ति रिपवः तदा विद्वेषणं कुरु। यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम्। इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत्। मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च। दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय। हन्तु ते मुसलः शत्रून् असनेः पतनादिव। शत्रुदेहान् हलं तीक्ष्णं करोतु सकलीकृतान्। हन्तु गात्राणि शत्रूणां दंष्ट्रा वाराहि ते शुभे। सिंहदंष्ट्रैः पादनखैः हत्वा शत्रून् सुदुस्सहान्। पादैर्निपीड्य शत्रूणां गात्राणि महिषो यथा। तां स्ताडयन्ति शृङ्गाभ्यां रिपुं नाशय मेधुना। किमुक्तैर्बहुभिर्वाक्यै अचिराच्छत्रुनाशनं। कुरु वश्यं कुरु वाराहि भक्तवत्सले। एतत् किरातवाराह्यं स्तोत्रमापन्निवारणं। मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदम्। त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते। मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये। तार्क्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः। अचिराद्दुस्तरं साध्यं हस्तेनाकृष्य दीयते। एवं ध्यायेत् जपेत् देवीम् आकर्षणफलं लभेत्। अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम्। एवं ध्यायेत् जपेत् देवीं जनवश्यमाप्नुयात्। दंष्ट्राधृतभुजां नित्यं प्राणवायुं प्रयच्छति। दूर्वास्यां संस्मरेत् देवीं भूलाभं याति बुद्धिमान्। सकलेष्टार्थदा देवी साधकस्तत्र दुर्लभः। इति श्री किरातवाराही स्तोत्रं सम्पूर्णम्। उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये। स्वापहीनां मदालस्याम् अप्रमत्तामतामसीं दंष्ट्राकरालवदनां विकृतास्यां महारवाम्। ऊर्ध्वकेशीम् उग्रधरां सोमसूर्याग्निलोचनां। लोचनाग्निस्फुलिङ्गाद्यैर्भस्मीकृत्वा जगत्त्रयं मोदयन्तीम् अट्टहासैर्मुहुर्मुहुः। खड्गं च मुसलं चैव पासं शोणितपात्रकम्। दधतीं पञ्चशाखैस्वैः स्वर्णाभरणभूषितां। गुञ्जामालां शङ्खमालां नानारत्नविभूषितां। वैरिपत्नी कण्ठसूत्रच्छेदनक्षुररूपिणीं। क्रोधोद्धतां प्रजाहन्तृक्षुरिकेव स्थितां सदा। जितरम्भोरुयुगलां रिपुसंहारताण्डवीं। रुद्रशक्तिं परां व्यक्तां ईश्वरीं परदेवतां। विभज्य कण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपुः। गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः। कपोतायाश्च वाराहि पतत्यसनया रिपौ। सर्वशत्रुं च शुष्यन्ति कम्पन्ति सर्वव्याधयः। विधुविष्णुशिवेन्द्राद्य मृत्युभीतिपरायणाः। एवं जगत्त्रयक्षोभकारकक्रोधसंयुतां साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः। प्रचरन्तीं भक्षयामि तपःसाधक ते रिपून्। तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां। स्वगस्रुन्मांसमेधोऽस्ति मज्जा शुक्लानि सर्वदा। भक्षयन्तीं भक्तशत्रो रचिरात् प्राणहारिणीं।
एवं विधां महादेवीं याचेऽहं शत्रुपीडनम्। शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमी। सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः। तस्मादवश्यं शत्रूणां वाराहि कुरु नाशनम्। पातुमिच्छामि वाराहि देवी त्वं रिपुकर्मतः। मारयसु महादेवी तत्कथां तेन कर्मणा। आपदः शत्रुभूताय ग्रहोद्धाराजकाश्च याः। नानाविधाश्च वाराहि स्तम्भयासु निरन्तरम्। शत्रुग्रामगृहान् देशान् राष्ट्राण्यपि च सर्वदा। उच्चाटयासु वाराहि वृकवत्प्रमदासु तान्। अमुकामुकसंज्ञाश्च शत्रूणां च परस्परम्। विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनम्। यथा नश्यन्ति रिपवः सदा विद्वेषणं कुरु। यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम्। इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत्। मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च। दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय। हन्तु ते मुसलः शत्रून् असनेः पतनादिव। शत्रुदेहान् हलं तीक्ष्णं करोतु सकलीकृतान्। हन्तु गात्राणि शत्रूणां दंष्ट्रा वाराहि ते शुभे। सिंहदंष्ट्रैः पादनखैः हत्वा शत्रून् सुदुस्सहान्। पादैर्निपीड्य शत्रूणां गात्राणि महिषो यथा। तांस्ताडयन्ति शृङ्गाभ्यां रिपुं नाशय मेधुना। किमुक्तैर्बहुभिर्वाक्यै अचिराच्छत्रुनाशनं। कुरु वश्यं कुरु वाराहि भक्तवत्सले। एतत् किरातवाराह्यं स्तोत्रमापन्निवारणं। मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदम्। त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते। मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये। ताक्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः। अचिराद्दुस्तरं साध्यं हस्तेनाकृष्य दीयते। एवं ध्यायेत् जपेत् देवीम् आकर्षणफलं लभेत्। अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम्। एवं ध्यायेत् जपेत् देवीं जनवश्यमाप्नुयात्। दंष्ट्राधृतभुजां नित्यं प्राणवायुं प्रयच्छति। दूर्वास्यां संस्मरेत् देवीं भूलाभं याति बुद्धिमान्। सकलेष्टार्थदा देवी साधकस्तत्र दुर्लभः। इति श्री किरातवाराही स्तोत्रं सम्पूर्णम्। उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये। स्वापहीनां मदालस्याम् अप्रमत्तामतामसीं दंष्ट्राकरालवदनां विकृतास्यां महारवाम्। ऊर्ध्वकेशीम् उग्रधरां सोमसूर्याग्निलोचनां। लोचनाग्निस्फुलिङ्गाद्यैर्भस्मीकृत्वा जगत्त्रयं मोदयन्तीम् अट्टहासैर्मुहुर्मुहुः। खड्गं च मुसलं चैव पाशं शोणितपात्रकम्। दधतीं पञ्चशाखैस्वैः स्वर्णाभरणभूषितां। गुञ्जामालां शङ्खमालां नानारत्नविभूषिताम्। वैरिपत्नी कण्ठसूत्रच्छेदनक्षुररूपिणीं। क्रोधोद्धतां प्रजाहन्तृक्षुरिकेव स्थितां सदा। जितरम्भोरुयुगलां रिपुसंहारताण्डवीं। रुद्रशक्तिं परां व्यक्तां ईश्वरीं परदेवतां। विभज्य कण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपुः। गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः। कपोतायाश्च वाराहि पतत्यसनया रिपो। सर्वशत्रुं च शुष्यन्ति कम्पन्ति सर्वव्याधयः। विधुविष्णुशिवेन्द्राद्य मृत्युभीतिपरायणाः। एवं जगत्त्रयक्षोभकारकक्रोधसंयुतां साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः।
प्रचरन्तीं भक्षयामि तपःसाधक ते रिपून्। तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां स्वगस्त्रुन्मांसमेधोऽस्ति मज्जा शुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रो रचिरात् प्राणहारिणीम् एवं विधां महादेवीं याचेऽहं शत्रुपीडनम्। शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमी सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः। तस्मादवश्यं शत्रूणां वाराहि कुरु नाशनं पातुमिच्छामि वाराहि देवी त्वं रिपुकर्मतः। मारयसु महादेवी तत्कधां तेन कर्मणा आपदः शत्रुभूताय ग्रहोद्धाराजकाश्चयाः। नानाविधाश्च वाराहि स्तम्भयासु निरन्तरं शत्रुग्रामगृहान् देशान् राष्ट्राण्यपि च सर्वदा उच्चाटयासु वाराहि वृकवत्प्रमदासु तान् अमुकामुकसंज्ञाश्च शत्रूणां च परस्परम् विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपव तदा विद्वेषणं कुरु यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय। हन्तु ते मुसलः शत्रून् असनेः पतनादिव शत्रुदेहान् हलं तीक्ष्णं करोतु सकलीकृतान्। हन्तु गात्राणि शत्रूणां दंष्ट्रा वाराहि ते शुभे सिंहदंष्ट्रैः पादनखैः हत्वा शत्रून् सुदुस्सहान्। पादैर्निपीड्य शत्रूणां गात्राणि महिषो यथा तांस्ताडयन्ति शृङ्गाभ्यां रिपुं नाशय मेधुना किमुक्तैर्बहुभिर्वाक्यै अचिराच्छत्रुनाशनं कुरु वश्यं कुरु वाराहि भक्तवत्सले। एतत् किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदम् त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये तार्क्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः अचिराद्दुस्तरं साध्यं हस्तेनाकृष्य दीयते एवं ध्यायेत् जपेत् देवीम् आकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेत् जपेत् देवीं जनवश्यमाप्नुयात् दंष्ट्राधृतभुजां नित्यं प्राणवायुं प्रयच्छति दूर्वास्यां संस्मरेत् देवीं भूलाभं याति बुद्धिमान् सकलेष्टार्थदा देवी साधकस्तत्र दुर्लभः। इति श्री किरातवाराही स्तोत्रं सम्पूर्णम्। उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये स्वापहीनां मदालस्याम् अप्रमत्तामतामसीं दंष्ट्राकरालवदनां विकृतास्यां महारवाम् ऊर्ध्वकेशीम् उग्रधरां सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाद्यैर्भस्मीकृत्वा जगत्त्रयं मोदयन्तीम् अट्टहासैर्मुहुर्मुहुः खड्गं च मुसलं चैव पासं सोनितपात्रकम् दधतीं पञ्चशाखैस्वै स्वर्णाभरणभूषितां गुञ्जामालां शङ्खमालां नानारत्नविभूषितां वैरिपत्नी कण्ठसूत्रच्छेदनक्षुररूपिणीं क्रोधोद्धतां प्रजाहन्तृक्षुरिकेव स्थितां सदा जितरम्भोरुयुगलां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तां ईश्वरीं परदेवतां विभज्य कण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपुः गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः कपोतायाश्च वाराहि पतत्यसनया रिपो
सर्वशत्रुं च शुष्यन्ति कम्पन्ति सर्वव्याधयः। विधुविष्णुशिवेन्द्राद्य मृत्युभीतिपरायणाः एवं जगत्त्रयक्षोभकारकक्रोधसंयुताम् साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्तीं भक्षयामि तपःसाधकते रिपून्। तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां स्वगस्रुन्मां समेधोऽस्ति मज्जा शुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रो रचिरात् प्राणहारिणीम् एवं विधां महादेवीं याचेऽहं शत्रुपीडनम्। शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमी सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः। तस्मादवश्यं शत्रूणां वाराहि कुरु नाशनं पातुमिच्छामि वाराहि देवी त्वं रिपुकर्मतः। मारयसु महादेवी तत्कथां तेन कर्मणा आपदः शत्रुभूताय ग्रहोद्धाराजकाश्च याः नानाविधाश्च वाराहि स्तम्भयासु निरन्तरं शत्रुग्रामगृहान् देशान् राष्ट्राण्यपि च सर्वदा उच्चाटयासु वाराहि वृकवत्प्रमदासु तान् अमुकामुकसंज्ञाश्च शत्रूणां च परस्परम् विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपव तदा विद्वेषणं कुरु यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय हन्तु ते मुसलः शत्रून् असनेः पतनादिव शत्रुदेहान् हलं तीक्ष्णं करोतु सकलीकृतान् हन्तु गात्राणि शत्रूणां दंष्ट्रा वाराहि ते शुभे सिंहदंष्ट्रैः पादनखैः हत्वा शत्रून् सुदुस्सहान् पादैर्निपीड्य शत्रूणां गात्राणि महिषो यथा तां स्ताडयन्ति शृङ्गाभ्यां रिपुं नाशय मेधुना किमुक्तैर्बहुभिर्वाक्यै अचिराच्छत्रुनाशनं कुरु वश्यं कुरु वाराहि भक्तवत्सले। एतत् किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदम् त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये तार्क्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः अचिराद्दुस्तरं साध्यं हस्तेनाकृष्य दीयते एवं ध्यायेत् जपेत् देवीम् आकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेत् जपेत् देवीं जनवश्यमाप्नुयात् दंष्ट्राधृतभुजां नित्यं प्राणवायुं प्रयच्छति दूर्वास्यां संस्मरेत् देवीं भूलाभं याति बुद्धिमान् सकलेष्टार्थदा देवी साधकस्तत्र दुर्लभः। इति श्री किरातवाराही स्तोत्रं सम्पूर्णम्। उग्ररूपां महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये स्वापहीनां मदालस्याम् अप्रमत्तामतामसीं दंष्ट्राकरालवदनां विकृतास्यां महारवाम् ऊर्ध्वकेशीम् उग्रधरां सोमसूर्याग्निलोचनां लोचनाग्निस्फुलिङ्गाद्यैर् भस्मीकृत्वा जगत्त्रयं मोदयन्तीम् अट्टहासैर्मुहुर्मुहुः खड्गं च मुसलं चैव पासं सोनितपात्रकम् दधतीं पञ्चशाखैस्वै स्वर्णाभरणभूषितां गुञ्जामालां शङ्खमालां नानारत्नविभूषिताम् वैरिपत्नी कण्ठसूत्रच्छेदनक्षुररूपिणीं क्रोधोद्धतां प्रजाहन्तृक्षुरिकेव स्थितां सदा जितरम्भोरुयुगलां रिपुसंहारताण्डवीं
रुद्रशक्तिं परां व्यक्ताम् ईश्वरीं परदेवताम् विभज्य कण्ठदंष्ट्राभ्यां पिबन्तीमसृजं रिपुः गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः कपोतायाश्च वाराही पतत्यसनया रिपो सर्वशत्रुं च शुष्यन्ति कम्पन्ति सर्वव्याधयः विधुविष्णुशिवेन्द्राद्य मृत्युभीतिपरायणाः एवं जगत्त्रयक्षोभकारकक्रोधसंयुताम् साधकानां पुरस्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्तीं भक्षयामि तपःसाधक ते रिपून् तेऽपि यानो ब्रह्मजिह्वा शत्रुमारणतत्परां स्वगस्सृन्मां समेधोऽस्ति मज्जा शुक्लानि सर्वदा भक्षयन्तीं भक्तशत्रो रचिरात् प्राणहारिणीम् एवं विधां महादेवीं याचेऽहं शत्रुपीडनम् शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमे सर्वशत्रुविनाशार्थं त्वामहं शरणं गतः तस्मादवश्यं शत्रूणां वाराहि कुरु नाशनं पातुमिच्छामि वाराहि देवी त्वं रिपुकर्मतः मारयसु महादेवी तत्कधां तेन कर्मणा आपदः शत्रुभूताय ग्रहोद्धाराजकाश्चयाः नानाविधाश्च वाराहि स्तम्भयासु निरन्तरं शत्रुग्रामगृहान् देशान् राष्ट्राण्यपि च सर्वदा उच्चाटयासु वाराहि वृकवत्प्रमदासु तान् अमुकामुकसंज्ञाश्च शत्रूणां च परस्परम् विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपव तदा विद्वेषणं कुरु यस्मिन् काले रिपुस्तम्भं भक्षणाय समर्पितम् इदानीमेव वाराहि भुङ्क्ष्वेदं कालमृत्युवत् मां दृष्ट्वा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वाराह्येतान् प्रमारय हन्तु ते मुसलः शत्रून् असनेः पतनादिव शत्रुदेहान् हलं तीक्ष्णं करोतु सकलीकृतान् हन्तु गात्राणि शत्रूणां दंष्ट्रा वाराहि ते शुभे सिंहदंष्ट्रैः पादनखैः हत्वा शत्रून् सुदुस्सहान् पादैर्निपीड्य शत्रूणां गात्राणि महिषो यथा तां स्ताडयन्ति शृङ्गाभ्यां रिपुं नाशय मेधुना किमुक्तैर्बहुभिर्वाक्यै अचिराच्छत्रुनाशनं कुरु वश्यं कुरु वाराहि भक्तवत्सले एतत् किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदम् त्रिसन्ध्यं पठते यस्तु स्तोत्रोक्तफलमश्नुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये तार्क्ष्यारूढां सुवर्णाभां जपेत्तेषां न संशयः अचिराद्दुस्तरं साध्यं हस्तेनाकृष्य दीयते एवं ध्यायेत् जपेत् देवीम् आकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेत् जपेत् देवीं जनवश्यमाप्नुयात् दंष्ट्राधृतभुजां नित्यं प्राणवायुं प्रयच्छति दूर्वास्यां संस्मरेत् देवीं भूलाभं याति बुद्धिमान् सकलेष्टार्थदा देवी साधकस्तत्र दुर्लभः इति श्री किरातवाराही स्तोत्रं सम्पूर्णम्। श्री वस्यवाराही स्तोत्रम् अथ ध्यानम्। तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्षयक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसन्दायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अध स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके वशीकरणकार्यार्था
पुरा देवेन निर्मितं तस्माद्वस्य वाराहि सर्वान्मेव समानय। यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वशं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वशं कुरु। मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेम मोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्थवर्धित्वा तत्तत्कार्य तत्र कर्षय। वशमस्तीति चैवात्र वश्यकार्येषु दृश्यते तथा मां कुरु वाराहि वश्यकार्य प्रदर्शय। वशीकरणबाणास्त्रं भक्त्या पद्धिनिवारणं तस्मात् वश्य वाराहि जगत्सर्ववशं कुरु। वश्यस्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति श्री अथर्वशिखायां श्री वश्यवाराही स्तोत्रं सम्पूर्णम्। श्री वश्यवाराही स्तोत्रम्। अथ ध्यानम्। तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्षयक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसन्दायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अध स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके। वशीकरणकार्यार्था पुरा देवेन निर्मितं तस्मात् वश्य वाराहि सर्वान्मेव समानय। यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वशं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वशं कुरु। मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेम मोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्थवर्धित्वा तत्तत्कार्य तत्र कर्षय। वशमस्तीति चैवात्र वश्यकार्येषु दृश्यते तथा मां कुरु वाराहि वश्यकार्य प्रदर्शय। वशीकरणबाणास्त्रं भक्त्या पद्धिनिवारणं तस्मात् वश्य वाराहि जगत्सर्ववशं कुरु। वश्यस्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति श्री अथर्वशिखायां श्री वश्यवाराही स्तोत्रं सम्पूर्णम्। श्री वश्यवाराही स्तोत्रम्। अथ ध्यानम्। तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्षयक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसन्दायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अध स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके। वशीकरणकार्यार्था पुरा देवेन निर्मितं
तस्माद्वस्य वाराहि सर्वान्मेव समानय। यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वशं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वशं कुरु। मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेम मोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्थवर्धित्वा तत्तत्कार्य तत्र कर्षय। वशमस्तीति चैवात्र वश्य कार्येषु दृश्यते तथा मां कुरु वाराहि वश्य कार्य प्रदर्शय। वशीकरणबाणास्त्रां भक्त्या पद्धिनिवारणं तस्मात् वश्य वाराहि जगत्सर्ववशं कुरु। वश्य स्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति श्री अथर्वशिखायां श्री वश्यवाराही स्तोत्रं सम्पूर्णम्। श्री वश्यवाराही स्तोत्रम्। अथ ध्यानम्। तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्ष यक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसंदायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अध स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके। वशीकरणकार्यार्था पुरा देवेन निर्मितं तस्माद् वश्य वाराहि सर्वान्मेव समानय। यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वशं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वशं कुरु। मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेम मोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्थवर्धित्वा तत्तत्कार्य तत्र कर्षय। वशमस्तीति चैवात्र वश्य कार्येषु दृश्यते तथा मां कुरु वाराहि वश्य कार्य प्रदर्शय। वशीकरणबाणास्त्रां भक्त्या पद्धिनिवारणं तस्मात् वश्य वाराहि जगत्सर्ववशं कुरु। वश्य स्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति श्री अथर्वशिखायां श्री वश्यवाराही स्तोत्रं सम्पूर्णम्। श्री वश्यवाराही स्तोत्रम्। अथ ध्यानम्। तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्ष यक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसंदायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अध स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके। वशीकरणकार्यार्था पुरा देवेन निर्मितं तस्माद् वश्य वाराहि सर्वान्मेव समानय।
यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वसं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वसं कुरु। मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेम मोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्धवर्धित्वा तत्तत्कार्य तत्र कर्षय। वसमस्तीति चैवात्र वस्य कार्येषु दृश्यते तथा मां कुरु वाराहि वस्य कार्य प्रदर्शय। वशीकरणबाणास्त्रं भक्त्या पद्धिनिवारणं तस्मात् वस्य वाराहि जगत्सर्ववशं कुरु। वस्य स्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति श्री अथर्वशिखायां श्री वस्यवाराही स्तोत्रं सम्पूर्णम्। श्री वस्यवाराही स्तोत्रम्। अथ ध्यानम्। तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्षयक्षदलिनी वाचाचलावारिणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसन्दायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अध स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके। वशीकरणकार्यार्था पुरा देवेन निर्मितं तस्मात् वस्य वाराहि सर्वान् वसमानय। यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वसं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वसं कुरु। मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेम मोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्धवर्धित्वा तत्तत्कार्य तत्र कर्षय। वसमस्तीति चैवात्र वस्य कार्येषु दृश्यते तथा मां कुरु वाराहि वस्य कार्य प्रदर्शय। वशीकरणबाणास्त्रं भक्त्या पद्धिनिवारणं तस्मात् वस्य वाराहि जगत्सर्ववशं कुरु। वस्य स्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति श्री अथर्वशिखायां श्री वस्यवाराही स्तोत्रं सम्पूर्णम्। श्री वस्यवाराही स्तोत्रम्। अथ ध्यानम्। तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्षयक्षदलिनी वाचाचलावारिणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसन्दायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अध स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके। वशीकरणकार्यार्था पुरा देवेन निर्मितं तस्मात् वस्य वाराहि सर्वान् वसमानय। यथा राजा महाज्ञानं
वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वसं कुरु चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वसं कुरु मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेममोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्धवर्धित्वा तत्तत्कार्य तत्र कर्षय वसमस्तीति चैवात्र वस्य कार्येषु दृश्यते तथा मां कुरु वाराहि वस्य कार्यप्रदर्शय वशीकरणबाणास्त्रां भक्त्या पद्धिनिवारणं तस्मात् वस्य वाराहि जगत्सर्ववशं कुरु वस्य स्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः इति श्री अथर्वशिखायां श्री वस्यवाराही स्तोत्रं सम्पूर्णम्। श्री वस्यवाराही स्तोत्रम् अथ ध्यानम्। तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्ष यक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसंदायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अथ स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके वशीकरणकार्यार्था पुरा देवेन निर्मितं तस्मात् वस्य वाराहि सर्वान्मे वसमानय यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वसं कुरु चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वसं कुरु मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेममोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्धवर्धित्वा तत्तत्कार्य तत्र कर्षय वसमस्तीति चैवात्र वस्य कार्येषु दृश्यते तथा मां कुरु वाराहि वस्य कार्यप्रदर्शय वशीकरणबाणास्त्रां भक्त्या पद्धिनिवारणं तस्मात् वस्य वाराहि जगत्सर्ववशं कुरु वस्य स्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः इति श्री अथर्वशिखायां श्री वस्यवाराही स्तोत्रं सम्पूर्णम्। श्री वस्यवाराही स्तोत्रम् अथ ध्यानम्। तारे तारिणि देवी विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्ष यक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसंदायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अथ स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके वशीकरणकार्यार्था पुरा देवेन निर्मितं तस्मात् वस्य वाराहि सर्वान्मे वसमानय यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु
मह्यं ददाति वाराहि यथा त्वं वसमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वसं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वसं कुरु। मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेम मोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्धवर्धित्वा तत्तत्कार्य तत्र कर्षय। वसमस्तीति चैवात्र वस्य कार्येषु दृश्यते तथा मां कुरु वाराहि वस्य कार्यप्रदर्शय। वशीकरणबाणास्त्रां भक्त्या पद्धिनिवारणं तस्मात् वस्य वाराहि जगत्सर्ववशं कुरु। वस्य स्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति श्री अथर्वशिखायां श्री वस्यवाराही स्तोत्रं सम्पूर्णम्। श्री वस्यवाराही स्तोत्रम्। अथ ध्यानम्। तारे तारिणि देवि विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्ष यक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसंदायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अथ स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके वशीकरणकार्यार्था पुरा देवेन निर्मितं तस्मात् वस्य वाराहि सर्वान्मे वसमानय। यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय। अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वसं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वसं कुरु। मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेम मोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्धवर्धित्वा तत्तत्कार्य तत्र कर्षय। वसमस्तीति चैवात्र वस्य कार्येषु दृश्यते तथा मां कुरु वाराहि वस्य कार्यप्रदर्शय। वशीकरणबाणास्त्रां भक्त्या पद्धिनिवारणं तस्मात् वस्य वाराहि जगत्सर्ववशं कुरु। वस्य स्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति श्री अथर्वशिखायां श्री वस्यवाराही स्तोत्रं सम्पूर्णम्। श्री वस्यवाराही स्तोत्रम्। अथ ध्यानम्। तारे तारिणि देवि विश्वजननी प्रौढप्रतापान्विते तारे दिक्षु विपक्ष यक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महा सौभाग्यसंदायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम्। अथ स्तोत्रम्। अश्वारूढे रक्तवर्णे स्मितसौम्यमुखाम्बुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके वशीकरणकार्यार्था पुरा देवेन निर्मितं तस्मात् वस्य वाराहि सर्वान्मे वसमानय। यथा राजा महाज्ञानं वस्त्रं धान्यं महावसु मह्यं ददाति वाराहि यथा त्वं वसमानय।
अन्तर्बहिश्च मनसि व्यापारेषु सभाषु च यथा मामेवं स्मरति तथा वश्यं वशं कुरु। चामरं दोलिकां छत्रं राजचिह्नानि यच्छति अभीष्टं सम्प्रदो राज्यं यथा देवि वशं कुरु। मन्मथस्मरणाद्राम रतिर्यातु मया सह स्त्रीरत्नेषु महत्प्रेम तथा जनय कामदे। मृगपक्ष्यादयः सर्वे मां दृष्ट्वा प्रेम मोहिताः अनुगच्छति मामेव त्वत्प्रसादात् दयां कुरु। वशीकरणकार्यार्था यत्र यत्र प्रयुञ्जति सम्मोहनार्धवर्धित्वा तत्तत्कार्य तत्र कर्षय। वशमस्तीति चैवात्र वश्यकार्येषु दृश्यते तथा मां कुरु वाराहि वश्यकार्य प्रदर्शय। वशीकरणबाणास्त्रं भक्त्या पद्धिनिवारणं तस्मात् वश्य वाराहि जगत्सर्ववशं कुरु। वश्यस्तोत्रमिदं देव्या त्रिसन्ध्यं यः पठेन्नर अभीष्टं प्राप्नुयात् भक्तो रमां राज्यं यथापि वः। इति श्री अथर्वशिखायां श्री वश्यवाराही स्तोत्रं सम्पूर्णम्।